श्रीमद्वाल्मीकिरामायणम् अयोध्याकाण्डम् 91तमः सर्गः। कृतबुद्धिं निवासाय तत्रैव स मुनिः तदा भरतं कैकेयीपुत्रम् आदित्येन निमन्त्रयत्। अब्रवीत् भरतस्तु एनं ननु इदं भवता कृतं पाद्यम् अर्घ्यम् आतिथ्यं वने यद् उपपद्यते। अत उवाच भरद्वाजः भरतं प्रहसन्निव, जाने त्वां प्रीतिसंयुक्तं तुष्येः त्वं येन केनचित्। सेनायाः तु तवैव अस्याः कर्तुमिच्छामि भोजनं। मम प्रीतिः यथा रूपा त्वम् अर्हः मनुजर्षभ। किमर्थं चापि निक्षिप्य दूरे बलमिह आगतः, कस्मात् न इह उपयातो असि स बलः पुरुषर्षभ। भरतः प्रत्युवाच इदं प्राञ्जलिस्तं तपोधनं, न सैन्येन उपयातो अस्मि भगवद्भयात्। राज्ञा हि भगवन्नित्यं राजपुत्रेण वा तथा यत्नतः परिहर्तव्या विषयेषु तपस्विनः। वाजिमुख्या मनुष्याश्च माताश्च वरवारणाः प्रच्छाद्य भगवन् भूमिं महतीम् अनुयान्ति मां। ते वृक्षान् उदकं भूमिम् आश्रमेषु उटजांस्तथा न हिंस्युः इति तेन अहम् एक एव आगतः। ततः आनीयतामितः सेना इति आज्ञप्तः परमर्षिणा। तथा अनुचक्रे भरतः सेनायाः समुपागमम्। अग्निशालां प्रविश्य प्रीत्वा आप परिमृज्य च आतिथ्यस्य क्रियाहेतोः विश्वकर्माणम् आह्वयत्। आह्वये विश्वकर्माणम् अहं त्वष्टारमेव च। आतिथ्यं कर्तुमिच्छामि तत्र मे संविधीयताम्। आह्वये लोकपालान् स्त्रीन् देवान् शक्रपुरोगमान्। आतिथ्यं कर्तुमिच्छामि तत्र मे संविधायताम्। प्राक्स्रोतसश्च या नद्यः तिर्यक्स्रोतस एव च पृथिव्याम् अन्तरिक्षे च सम् आयान्तु अद्य सर्वशः। अन्याः स्रवन्तु मैरेयं सुराम् अन्याः सुनिष्ठिताम्। अपराश्च उदकं शीतम् इच्छुकाण्डरस उपमम्। आह्वये देवगन्धर्वान् विश्वावसु हहाहुहून्। तथैव अप्सरसः देवगन्धर्वैश्चापि सर्वशः। घृदाचीं मदविश्वाचीं मिश्रकेशीम् अलम्बुषां नागदत्तां च हेमां च सोमाम् अद्रिकृतस्थलीं। शक्रं याश्च उपतिष्ठन्ति ब्रह्माणं याश्च भामिनीः सर्वाः तुम्बुरुणा सार्धम् आह्वये सपरिच्छदाः। वनं कुरुषु यद्दिव्यं वासो भूषणपत्रवत् दिव्यनारीफलं शश्वत् तत्कै कौबेरम् इहयेव तु इह मे भगवान् सोमः विदत्ताम् अन्नमुत्तमं। भक्ष्यं भोज्यं च चोष्यं च लेह्यं च विविधं बहु विचित्राणि च माल्यानि प्रच्युतानि च सुरादीनि च पयोनि मांसानि विविधानि च। एवं समाधिना युक्तः तेजसा प्रतिमेन च शिक्षा स्वरसमायुक्तं सुव्रतश्च अब्रवीत् मुनिः। मनसा ध्यायतस्तस्य प्राङ्मुखस्य कृताञ्जलेः आजग्मुः तानि सर्वाणि दैवतानि पृथक् पृथक्। मलयं दुर्धरं चैव ततः स्वेदनुदो अनिलः उपस्पृश्य ववौ युक्त्या सुप्रियात्मा सुखं शिवः। ततो अभ्यवर्षन्त गणाः दिव्याः कुसुमवृष्टयः देवदुन्दुभिघोषश्च दिक्षु सर्वासु शुश्रुवे। प्रभुः च उत्तमा वाता ननृतुश्च अप्सरो गणाः प्रजगुः देवगन्धर्वाः वीणा प्रमुचुः स्वरान्। सशब्दः ध्यां च भूमिं च प्राणिनां श्रवणानि च विवेश उच्च अवचः श्लक्ष्णः समो लयगुणान्वितः। तस्मिन् एवं गते शब्दे दिव्ये श्रोत्रसुखे नृणां ददश्च भरतं सैन्यं विधानं विश्वकर्मणः। बभूव हि समा भूमिः समन्तात् पञ्चयोजनं शाद्वलैर्बहुभिश्छन्नाः नीलवैडूर्यसन्निभैः। तस्मिन् बिल्वाः कपित्ताश्च पनसा बीजपूरकाः
आमलक्यः बभूवुश्च सुचूताश्च फलभूषिताः उत्तरेभ्यः कुरुभ्यश्च वनं दिव्य उपभोगवत् आजगामनदी सौम्या तीरजैर्बहुभिः वृता चतुश्शालानि शुभ्राणि शालाश्च गजवाजिनां हर्म्यप्रासादसंयुक्ततोरणानि शुभानि च सितमेघनिभं चापि राजवेश्मसुतोरणं शुक्लमाल्याकृत आकारं दिव्यगन्धसमुच्छितं चतुरस्रम् असम्बादं शयन आसनयानवत् दिव्यैः सर्वरसैर्युक्तं दिव्यभोजनवस्त्रवत् उपकल्पित सर्व अन्नं द्यौतनिर्मलभाजनं सर्व आसनं श्रीमत् सुआस्तीर्ण शयनोत्तमं प्रविवेश महाबाहुः अनुज्ञातः महर्षिणा वेश्मतद्रत्नसम्पूर्णं भरतः कैकेयीसुतः अनुजग्मुश्च ते सर्वे मन्त्रिणः सुवसपुरोहिताः बभूवुश्च मुदा युक्ताः तं दृष्ट्वा वेश्मसंविधिम् तत्र राज आसनं दिव्यं व्यजनं छत्रमेव च भरतः मन्त्रिभिः सार्धम् अभ्यवर्तत राजवत् आसनं पूजयामास रामाय अभिप्रणम्य च बालव्यजनमादाय न्यषीदत् सचिवासने आनुपूर्व्यात् निषेधुश्च सर्वे मन्त्रिपुरोहिताः ततः सेनापतिपश्चात् प्रशस्ताः च न्यषीदत ततस्तत्र मुहूर्तेन नद्यः पायसकर्दमाः उपातिष्ठन्तवरदं भरद्वाजस्य शासनात् आसाम् उभयतः कूलं पाण्डुमृत्तिकलेपनाः रम्याश्च आवसताः दिव्याः ब्राह्मणस्य प्रसादजाः तेन एव च मुहूर्तेन दिव्याभरणभूषिताः आगुः 20,000 ब्रह्मणा प्रहिताः स्त्रियः सुवर्णं मणिमुक्तेन प्रवालेन च शोभिताः आगुः 20,000 कुबेरप्रहिता श्रियः याभिः गृहीतः पुरुषः स उन्माद इव लक्ष्यते आगुः 20,000 नन्दनात् अप्सरोगणाः नारदस्तुम्बुरुगोपः प्रभया सूर्यवर्चसः एते गन्धर्वराजानः भरतस्य अग्रतः जगुः अलम्बुषा मिश्रकेशी पुण्डरीक अथ वामना नृत्यन्तवरदं भरद्वाजस्य शासनात् यानि माल्यानि देवेषु यानि चैत्ररथे वने प्रयागे तानि अदृश्यन्त भरद्वाजस्य तेजसा बिल्वा मार्दङ्गिका आसन् शय्याग्रहाः विभीतिकाः अश्वत्थानर्तकाश्च आसन् भरद्वाजस्य तेजसा ततः सरलतालाश्च तिलकाः स तमालकाः प्रहृष्टाः तत्र सम्पेतुः कुब्जा भूत्वा अथ वामनाः शिंशुपा आमलकी जम्बूः याश्च अन्या काननेलताः मालती मल्लिका जातिः याश्च अन्याः काननेलताः प्रमदा विग्रहं कृत्वा भारद्वाज आश्रमे अवसन् सुरं सुरापाः पिबत पायसं च बुभुक्षिताः मांसानि च सुमेध्यानि भक्ष्यन्तां यो यदिच्छति उच्छोद्य स्नापयन्ति स्म नदीतीरेषु वल्गुषु अपि ये एकमेकं पुरुषं प्रमदाः 7 च 8 च संवाहन्त्यः सम् आपेतुः नार्यः विपुललोचनाः परिमृज्य तदा अन्योन्यं पाययन्ति वराङ्गनाः हयान् गजान् करान् उष्ट्रान् तथैव सुरभेः सुतान् अभोजयन् वाहनपाः तेषां भोज्यं यथाविधि इक्षुंश मधुलाजांश्च भोजयन्ति स्म वाहनान् इक्ष्वाकुवरयोधानां चोदयन्तः महाबलाः न अश्वबन्धः अश्वम् अजानात् अत्र गजं कुञ्जरग्रहः मत्तप्रमत्तमुदिताः सा चमोः तत्र सम्बभौ तर्षिता सर्वकामेश्च रक्तचन्दनरूषिताः अप्सरोगणसंयुक्ताः सैन्यावाचमुदीरयन् न एव अयोध्यां गमिष्यामः न गमिष्याम दण्डकान् कुशलं भरतस्य अस्तु रामस्य अस्तु तथा सुखम् इति पादात योधाश्च
हस्ति अश्व आरोहबन्धकाः अनाथाः तं विधिं लब्ध्वा वाचमेताम् उदीरयन् सम्प्रहृष्टाः विनेदुस्ते नराः तत्र सहस्रशः भरतस्य अनुयातारः स्वर्गो अयमिति च अब्रुवन् नृत्यन्तश्च हसन्तश्च गायन्तश्चैव सैनिकाः समन्तात् परिधावन्तः माल्य उपेताः सहस्रशः ततो भुक्तवतां तेषां तद् अन्नम् अमृतोपमं दिव्यान् उद्वीक्ष्य भक्ष्यान् तान् अभवत् भक्षणे मतिः प्रेष्याः चेट्यश्च वध्वश्च बलस्थाः चापि सर्वशः बभूवुः ते भृशं प्रीताः सर्वे च अहतवाससः कुञ्जराश्च कर उष्ट्रश्च गो अश्वाश्च मृगपक्षिणः बभूवुः सुभृताः तत्र न अतो हि अन्यम् अकल्पयत् न अशुक्लवासाः तत्र आसीत् क्षुदितः मलिनो अपि वा रजसा दुस्तकेशः वा नरः कश्चित् अदृश्यत आजैश्चापि च वराहैः निष्ठान्नवरससञ्चयैः फलनिर्यूह संसिद्धैः सूपैर्गन्धरस अन्वितैः पुष्पध्वजवतीः पूर्णाः शुक्लस्य अन्नस्य च अभितः ददृशुः विस्मिताः तत्र नरा लौहीः सहस्रशः बभूवुः वनपार्श्वेषु कूपाः पायसकर्दमाः ताश्च कामधुगा गावः द्रुमाश्च आसन् मधुच्युतः वाप्यः मैरेयपूर्णाश्च मृष्टमांसचयैः वृताः प्रतप्तपिटरैश्चापि मार्गमायूरकौकुटैः पात्रीणां च सहस्राणि स्थालीनां नियुतानि च नर्बुदानि च पात्राणि शतकुम्भमयानि च स्थाल्यः कुम्भ्यः करम्ब्यश्च दधिपूर्णाः सुसंस्कृताः यौवनस्तस्य गौरस्य कपित्तस्य सुगन्धिनः ह्रदाः पूर्णा रसालस्य दध्नः श्वेतस्य च अपरे बभूवुः पायसस्य अन्ये शर्कराणां च सञ्चयाः कल्कांश्चूर्णकाषायांश्च स्नानानि विविधानि च ददृशुः भाजनस्थानि तीर्थेषु सरितां नराः शुक्लान् अंशुमतश्चापि दन्तधावन सञ्चयान् शुक्लां चन्दनकल्कांश्च समुद्रेषु तिष्ठतः दर्पणान् परिमृष्टांश्च वाससां चापि सञ्चयान् पादुक उपानहं चैव युग्मानि अत्र सहस्रशः आञ्जनीः खङ्गतान् कूर्चान् छत्राणि च धनूंषि च मर्मत्राणानि चित्राणि शयनानि आसनानि च प्रतिपानह्रदान् पूर्णान् कर उष्ट्र गजवाजिनाम् अवगाह्य सुतीर्थांश्च ह्रदान् स उत्फलपुष्करान् आकाशवर्णप्रतिमान् स्वच्छतोयान् सुकोप्लवान् नीलवैढूर्यवर्णांश्च मृदून् यवससञ्चयान् निर्वापार्थं पशूनां ते ददृशुः तत्र सर्वशः व्यस्मयन्तः मनुष्याः ते स्वप्नकल्पं तत् अद्भुतं दृष्ट्वा आतिथ्यं कृतं तादृग्भरतस्य महर्षिणा इत्येवं रममाणानां देवानामिव नन्दने भरद्वाज आश्रमे रम्ये सा रात्रिः अत्यवर्तत प्रतिजग्मुश्च तास् नद्यः गन्धर्वाश्च यथागतं भरद्वाजम् अनुज्ञाप्य ताश्च सर्वा वराङ्गनाः तथैव मत्ता मदिरोत्कटा नराः तथैव दिव्या अगरुचन्दन उच्चिताः तथैव दिव्या विविधा स्रग् उत्तमाः पृथक् विकीर्णा मणिजैः प्रवर्धिताः इतिहासे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 91तमः सर्गः। सीतारामाभ्यां नमः। 92तमः सर्गः। ततस्तां रजनीं व्युष्य भरतः सपरिच्छदः
कृत आतिथ्यः भरद्वाजं कामादभिजगामः तं ऋषिः पुरुषव्याघ्रं प्रेक्ष्य प्राञ्जलिम् आगतम् हुत अग्निहोत्रः भरतं भरद्वाजः अभ्यभाषत कच्चित् अत्र सुखारात्रिः तव अस्मद्विषये गथा समग्रः ते जनः कच्चित् आतिथ्ये शंसमे अनग तमुवाच अञ्जलिं कृत्वा भरतो अभिप्रणम्य च आश्रमात् निष्क्रान्तं ऋषिम् उत्तमतेजसम् सुकोशितो अस्मि भगवन् समग्रबलवाहनः बलवत्तर्पितश्च अहं बलवान् भगवन् त्वया अपेतक्लमसन्तापाः सुभिक्षाः सुप्रतिश्रयाः अपि प्रेष्यान् उपादाय सर्वे सुसुक उषिताः आमन्त्रये अहं भगवन् कामं त्वां ऋषिसत्तम समीपं प्रस्थितं भ्रातुः मैत्रेण ईक्षस्व चक्षुषा आश्रमं तस्य धार्मिकस्य महात्मनः आचक्ष्व कथमः मार्गः कियान् इति च शंसमे इति पृष्टः तो भरतं भ्रातृदर्शनलालसं प्रत्युवाच महातेजा भरद्वाजः महातपाः भरत तृतीयेषु योजनेषु अजने वने चित्रकूटगिरिः तत्र रम्यनिर्जरकाननः उत्तरं पार्श्वमासाद्य तस्य मन्दाकिनी नदी पुष्पितद्रुमसञ्चन्ना रम्यपुष्पितकानना अनन्तरं तत्सरितश्चित्रकूटं च पर्वतं तयोः पर्णकुटीं तात तत्र तौ वसतो ध्रुवं दक्षिणेन च मार्गेण सव्यदक्षिणेमेव च गजवाजिसमाकीर्णां वाहिनीपते वाहयस्व महाभाग ततो द्रक्ष्यसि राघवं प्रयाणम् इति च श्रुत्वा राजराजस्य योषितः हित्वा यानार्हाः ब्राह्मणं पर्यवारयन् वेपमाना कृशाः दीना सह देव्या सुमित्रया कौसल्या तत्र जग्राह कराभ्यां चरणौ मुनेः असमृद्धेन कामेन सर्वलोकस्य गर्हिता कैकेयी तत्र जग्राह चरणौ स व्यपत्रपा तं आगम्य भगवन्तं महामुनिम् अदूरात् भरतस्य एव तस्थौ दीनमनाः तदा तत्र पप्रच्छ भरतं भरद्वाजः महामुनिः विशेषं यातुमिच्छामि मातॄणां तव राघव एवमुक्तस्तु भरतः भरद्वाजेन धार्मिकः उवाच प्राञ्जलिर्भूत्वा वाक्यं वचनकोविदः यामिमां भगवन् दीनां शोक अनशनकर्षितां पितुर्हि महिषीं देवीं देवतामिव पश्यसि येषां तं पुरुषव्याघ्रं सिंहविक्रान्तगामिनं कौसल्या सुषुवे रामं धातारम् अदितिः यथा अस्या वामभुजं श्लिष्टा या सा तिष्ठति दुर्मनाः इयं सुमित्रा दुःखार्ता देवी राज्ञश्च मध्यमा कर्णिकारस्य शाकेन शीर्णपुष्पावनान्तरे एतस्याः तौ सुतौ देव्याः कुमारौ देववर्णिनौ उभौ लक्ष्मणशत्रुघ्नौ वीरौ सत्यपराक्रमौ यस्याः कृते नरव्याघ्रौ जीवनाशं यतो गतौ राजा पुत्रविहीनश्च स्वर्गं दशरथो गतः क्रोधनाम् अकृतप्रज्ञां दृप्तां सुभगमानिनीम् ऐश्वर्यकामां कैकेयीम् अनार्यम् आर्यरूपिणीं मम एतां मातरं विद्धि नृशंसां पापनिश्चयां यतो मूलं हि पश्यामि व्यसनं महत् आत्मनः इत्युक्त्वा नरशार्दूलः बाष्पगद्गदया गिरा विनिश्वस्य च सतां राक्षः क्रुद्धः नागैव श्वसन् भरद्वाजः महर्षिः तं ब्रुवन्तं भरतं तदा प्रत्युवाच बुद्धिः इदं वचनमर्थवित् न दोषेण अवगन्तव्या कैकेयी भरतत्वया रामप्रव्राजनं हि एतत् सुख उदर्कं भविष्यति देवानां दानवानां च ऋषीणां भावितात्मनां हितमेव भविष्यति हि रामप्रव्राजनात् इह अभिवाद्य तु संसिद्धिः कृत्वा च एनं प्रदक्षिणम् आमन्त्र्य भरतः सैन्यं युज्यतामिति च अब्रवीत् ततो वाजिरतान् युक्त्वा दिव्यान् हेमविभूषितान् अद्यारोहत् प्रयाणार्थं बहुविधः जनः गजकन्या गजैश्च एव हेमकक्ष्यापताकिनः जीमूता इव घर्मान्ते सघोषा सम्प्रतस्तिरे
विविधानि अपि यानानि महान्ति च लघूनि च प्रययुः सुमहार्हाणि पादैः अपि पदातयः अथ यानप्रवेकैस्तु कौसल्या प्रमुखाः स्त्रियः रामदर्शनकाङ्क्षिण्यः प्रायैः मुदिताः तदा चन्द्रार्कतरुणाभासं नियुक्तां शिविकां शुभाम् आस्थाय प्रययौ श्रीमान् भरतः सपरिच्छदः सा प्रयाता महासेना गजवाजिसमाकुला दक्षिणां दिशमावृत्य महामेघैव उत्थितः वनानि च व्यतिक्रम्य जुष्टानि मृगपक्षिभिः गङ्गायाः परवेलायां गिरिषु अथ नदीषु अपि सा सम्प्रहृष्टद्विपवाजियूता वित्रासयन्ती मृगपक्षिसङ्गान् महद्वनं तत्प्रविगाहमाना रराजसेना भरतस्य तत्र इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 92तमः सर्गः। सीतारामाभ्यां नमः। 93तमः सर्गः। तया महत्यायायिन्या ध्वजिन्या वनसवनवासिनः अर्दिताः यूतपास्मत्ताः सयूताः सम्प्रदुद्रुवुः वृक्षाः पृषतमुख्याश्च रुरुवश्च समन्ततः दृश्यन्ते वनवाटेषु गिरिषु अपि नदीषु च स सम्प्रतस्ते धर्मात्मा प्रीतः दशरथात्मजः वृतः महत्यानादिन्या सेनया चतुरङ्गया सागरवोगनिभासेना भरतस्य महात्मनः महीं सञ्चादयामास प्रावृषीद्यामिव अम्बुदः तुरङ्गवोगैः अवतता वारणैश्च महाबलैः आलक्ष्य चिरं कालं तस्मिन् काले बभूव स गत्या दूरवद्वानं परिश्रान्तवाहनः उवाच वचनं श्रीमान् वसिष्ठं मन्त्रिणां वरं यादृशं लक्ष्यते रूपं यथा चैव वया श्रुतं व्यक्तं प्राप्ताः स्म तं देशं भरद्वाज यम् अब्रवीत् अयं गिरिश्चित्रकूटः तथा मन्दाकिनी नदी एतत् प्रकाशते दूरात् नीलं मेघनिभं वनं गिरेः सानूनि रम्याणि चित्रकूटस्य सम्प्रति वारणैः अवमृद्यन्ते मामकैः पर्वतोपमैः मुञ्चन्ति कुसुमानि एतेन गाः पर्वतसानुषु नीला इव आतप अपाये तोयधरागणाः किन्नराचरितं देशं पश्य शत्रुघ्न प्रवर्तते हयैः समन्तादाकीर्णं मकरैः इव सागरम् एते मृगगणा भान्ति शीघ्रवेगाः प्रचोदिताः वायुप्रविद्धाः शरदि मेघजाला इव अम्बरे कुर्वन्ति कुसुमापीडान् शिरस्सु सुरभीनमी मेघप्रकाशैः फलकैः दक्षिणात्या नरा यथा निष्कूजम् इव भूत्वा इदं वनं घोरप्रदर्शनम् अयोध्या इव जनाकीर्णाः सम्प्रति प्रतिभाति मे कुरैः उदीरितः रेणुः दिवं प्रच्छाद्य तिष्ठति तं वहति अनिलः शीघ्रं कुर्वन्निव मम प्रियं स्यन्दनान् स्तुरगः उपेतान् सूतमुख्यैः अधिष्ठितान् एतान् सम्पततः शीघ्रं पश्य शत्रुघ्न कानने एतान् वित्रासितान् पश्य बर्हिणः प्रियदर्शनान् एवमापततः शैलम् अधिवासं पतत्रिणः अतिमात्रम् अयं देशः मनोज्ञः प्रतिभाति मे तापसानां निवासो अयं व्यक्तं स्वर्गपतो अनग मृगीभिः सहिता बहवः पृषतावने मनोज्ञरूपा लक्ष्यन्ते कुसुमैरिव चित्रिताः साधुसैन्याः प्रतिष्ठन्तां विचिन्वन्तु च काननं यथा तौ पुरुषव्याघ्रौ दृश्येते रामलक्ष्मणौ भरतस्य वच श्रुत्वा पुरुषाः शस्त्रपाणयः विविशुः तद्वनं शूराः धूम अग्रं ददृशुस्ततः ते समालोक्य धूमाग्रम् ऊचुः भरतमागताः न अमनुष्ये भवति अग्निः
व्यक्तम् अत्रैव राघवौ अत्र नरव्याघ्रौ राजपुत्रौ परन्तपौ अन्ये रामोपमाः सन्ति व्यक्तमत्र तपस्विनः। तच्छ्रुत्वा भरतः तेषां वचनं साधु सम्मतं सैन्यान् उवाच सर्वान् स्थान् अमित्र बलमर्दनः यत्ता भवन्तः तिष्ठन्तो न इतः गन्तव्यम् अग्रतः अहमेव गमिष्यामि सुमन्त्रः धृतिरेव च। एवमुक्ताः ततः सैन्याः तत्र तस्तुः समन्ततः भरतः यत्र धूमाग्रं तत्र दृष्टिं समाददत् व्यवस्थिताया भरतेन सा चमूः निरीक्षमाणापि च भूमिमग्रतः बभूव हृष्टाः न चिरेण जानति प्रियस्य रामस्य समागतां तदा। इत्यार्षे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 93तमः सर्गः। सीतारामाभ्यां नमः। 94तमः सर्गः। दीर्घकाल उषितः तस्मिन् गिरौ गिरिवरप्रियः वैदेह्याः प्रियम् आकाङ्क्षन् स्वं च चित्तं विलोभयन् अत दाशरथिः चित्रं चित्रकूटम् अदर्शयत् भार्यामरसङ्काशः शचीमिव पुरन्दरः न राज्यभ्रंशनं भद्रे न सुहृद्भिः विना भवः मनो मे बाधते दृष्ट्वा रमणीयम् इमं गिरिं पश्येमम् अचलं भद्रे नानाद्विजगणायुधं शिखरैः खम् इव उद्भिदैः धातुमद्भिः विभूषितं केचित् रजतसङ्काशाः केचित् क्षतसन्निभाः पीतमाञ्जिष्टवर्णाश्च केचित् मणिवरप्रभाः पुष्पार्ककेतक आभाश्च केचित् ज्योतिरसप्रभाः विराजन्ते अचलेन्द्रस्य दशा धातुभिः विभूषिता नानामृगगणैः द्वीपितरुक्षगणैः वृतः अदुष्टैः भाति अयं शैलः बहुपक्षिसमाकुलः आम्रजम्बू असनैः लोद्रैः प्रियाळैर्पनसैर्ध्रुवैः अङ्कोळैः भव्यतिनशैः बिल्वतिन्दुकवेणुभिः काश्मरी अरिष्टवर्णैः मधुकैतिलकैरपि बदरी आमलकैर्नीपैः वेत्रधन्वनबीजकैः पुष्पवद्भिः फलोपेतैः छायावद्भिः मनोरमैः एवमादिभिः आकीर्णः श्रियं पुष्यति अयं गिरिः शैलप्रस्थेषु रम्येषु पश्य इमान् कामहर्षणान् किन्नरान् द्वन्द्वशः भद्रे रममाणान् मनस्विनः शाकावसक्तान् खड्गांश्च प्रवराणि अम्बराणि च पश्य विद्याधरस्त्रीणां क्रीडा उद्देशान् मनोरमान् जलप्रपातैः उद्भेदैः निष्पन्दैश्च क्वचित् स्रवद्भिः भाति अयं शैलः स्रवन् मद इव द्विपः गुहासमीरणः गन्धान् नाना पुष्पवहान् बहून् घ्राणतर्पणम् अभ्येत्य खं नरं न प्रहर्षयेत् यदीह शरदः अनेकाः त्वया सार्धम् अनिन्दिते लक्ष्मणेन च वत्स्यामि न मां शोकः प्रदर्शति बहुपुष्पफले रम्ये नानाद्विजगणायुधे विचित्रशिखरे हि अस्मिन् रतवान् अस्मि भामिनी अनेन वनवासेन मम प्राप्तं फलद्वयं पितुः च अनृण्यता धर्मे भरतस्य प्रियं तथा वैदेही रमसे कच्चित् चित्रकूटे मया सह पश्यन्ति विविधान् भावान् मनोवाक्कायसम्मतान् इदमेव अमृतं प्राहु राज्ञी राजर्षयः परे वनवासं भव अर्थाय प्रेत्य मे प्रपितामहाः शिलाः शैलस्य शोभन्ते विशाला शतशः अभितः बहुलैः वर्णैः नीलपीतसित अरुणैः निशीभ्रभान्ति अचलेन्द्रस्य हुताशनशिखा इव औषध्यः स्वप्रभालक्ष्म्या भ्राजमाना सहस्रशः केचिच्छयनिभा देशाः केचित् उद्यानसन्निभाः केचित् एकशिला भान्ति पर्वतस्य अस्य भामिनी
भित्त्वा इव वसुधां भाति चित्रकूटः समुत्थितः चित्रकूटस्य कूटो अयं दृश्यते सर्वतः शुभः कुष्ठस्थगर भूर्जपत्र उत्करच्छदान् कामिनां सु आस्तरान् पश्य कुशेशय दलायुतान् वृदिताश्च अपविद्धाश्च दृश्यन्ते कमलस्रजः कामिभिः वनिते पश्य फलानि विविधानि च बस्वौकसारां नलिनीम् अतीत्य ये इव उत्तरान् कुरून् पर्वतश्चित्रकूटो असौ बहुमूलफलोदकः इमं तु कालं वनिते विजिह्रवान् त्वया च सीते सगलक्ष्मणेन रतिं प्रपत्स्ये कुलधर्मवर्धिनीं सतां पति स्वैः नियमैः परैः स्थितः। इति श्री वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 94तमः सर्गः। सीतारामाभ्यां नमः। 95तमः सर्गः। अतः शैलाद्विनिष्क्रम्य मैथिलीं कौसलेश्वरः अदृश्यत् शुभजलां रम्यां मन्दाकिनीं नदीम् अब्रवीच वरारोहां चन्द्रचारुनिबाणनां विदेहराजस्य सुतां रामः राजीवलोचनः विचित्रपुलिनां रम्यां हंससारससेवितां कुसुमैः उपसम्पन्नां पश्य मन्दाकिनीं नदीं नानाविधैः तीरुरुहैः वृथां पुष्पफलद्रुमैः राजन्तीं राजराजस्य नलिनीमिव सर्वतः मृगयोतनिपीतानि कलुष अम्बांसि साम्प्रतं तीर्थानि रमणीयानि रतिं सञ्जनयन्ति मे जनदराः काले वल्कल उत्तरवाससः ऋषयस्तु अवगाहन्ते नदी मन्दाकिनी प्रिये आदित्यम् उपतिष्ठन्ते नियमात् ऊर्ध्वबाहवः एते परे विशालाक्षी मुनयः संश्रितव्रताः मारुत उद्धौतशिखरैः प्रनृत्त इव पर्वतः पादपैः पुष्पपत्राणि सृजद्भिः अभितः नदी क्वचित् मणिनिकाश उदां क्वचित् पुलिनशालिनीं क्वचित् सिद्धजन आकीर्णां पश्य मन्दाकिनीं नदीं निर्दूतान् वायुना पश्य विततान् पुष्पसञ्चयान् पोप्लूयमानान् अपरान् पश्य त्वं तनुमध्य मे पश्य एतद्वल्गुवचसः रताङ्ग आह्वयना द्विजाः अधिरोहन्ति कल्याणी निष्कूजन्त शुभागिरः दर्शनं चित्रकूटस्य मन्दाकिन्याश्च शोभने अधिकं पुरवासाच्च मन्ये तव च दर्शनात् विदूतकल्मषैः सिद्धैः तपो धमशम अन्वितैः नित्यविक्षोभितजलां विगाहस्व मया सह सखीवच्च विगाहस्व सीते मन्दाकिनीं नदीं कमलानि अवमज्जन्ति पुष्कराणि च भामिनी त्वं पौरजनवत् व्यालान् अयोध्यामिव पर्वतं मन्यस्व वनिते नित्यं सरयोवत् इमां नदीं लक्ष्मणश्चैव धर्मात्मा मन्निदेशे व्यवस्थितः त्वं च अनुकूला वैदेही प्रीतिं जनयति मम अपस्पृशन् त्रिशवणं मधुमूलपलाशनः न अयोध्यायै न राज्याय स्पृहये च त्वया सह इमां हिरम्यां गजयूतलोडितां निपीततोयां गजसिंहवानरैः सुपुष्पितां पुष्पभरैः अलङ्कृतां न सह अस्ति यः स्यात् न गतक्लमः सुखी इतीव रामः बहुसङ्गतं वचः प्रिया सहायः चरितं प्रतिब्रुवन् चचार रम्यं नयन अञ्जनप्रभं सचित्रकूटं रघुवंशवर्धनः। इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 95तमः सर्गः। सीतारामाभ्यां नमः। 96तमः सर्गः। तां तदा दर्शयित्वा तु मैथिलीं गिरिनिम्नगां निशसाद गिरिप्रस्थे सीतामांसेन चन्दयन् इदं मेद्यम् इदं स्वादु निष्ठप्तम् इदम् अग्निना एवमास्ते स धर्मात्मा सीतया सह राघवः तथा तत्र आसतः तस्य भरतस्य उपयायिनः सैन्यरेणुश्च शब्दश्च
प्रादुरास्थां नभस्पृशौ एतस्मिन्नन्तरे त्रस्ताः शब्देन महता ततः अर्दिता यूतपामत्ताः स यूताद् दुद्रुवुः दिशः स तं सैन्यसमुद्धूतं शब्दं शुश्राव राघवः तांश्च विप्रधृतान् सर्वान् यूतपान् अन्ववैचत तांश्च विप्रधृतान् दृष्ट्वा तं च श्रुत्वा महास्वनम् उवाच रामः सौमित्रीं लक्ष्मणं दीप्ततेजसं हन्त लक्ष्मण पश्य इह सुमित्रा सुप्रजास्त्वया भीमस्तनितगम्भीरं तुमुलः श्रूयते स्वनः गजयूतानि वा अरण्ये महिषा वा महावने वित्रासिता मृगाः सिंहैः सहसा प्रद्रुता दिशः राजपुत्रो वा मृगयाम् अटते वने अन्यद्वा श्वापदं किञ्चित् सौमित्रे ज्ञातुमर्हसि सुदुश्चरः गिरिश्च अयं पक्षिणामपि लक्ष्मण सर्वमेतद् यथा तत्त्वम् अभिज्ञातुमिह अर्हसि स लक्ष्मणः संत्वरितः सालमारुह्य पुष्पितं प्रेक्षमाणः दिशः सर्वाः पूर्वां दिशम् अवैक्षत उदङ्मुखः प्रेक्षमाणः ददर्श महतीं च मूं गज अश्वरथसंवादां यत्तैः युक्तां पदादिभिः ताम् अश्वरथसम्पूर्णां रथध्वजी विभूषितां शशंस सेनां स रामाय वचनं च इदमब्रवीत् अग्निं संशमयतु आर्यः सीता च भजतां गुहां सज्जं कुरुष्व चापं च शरांश कवचं तथा तं रामः पुरुषव्याघ्रः लक्ष्मणं प्रत्युवाचः अंग अवेक्षस्व सौमित्रे कस्य इमां मन्यसे च मों एवमुक्तस्तु रामेण लक्ष्मणः वाक्यमब्रवीत् दिदक्षन् इव तां सेनां ऋषितः पावको यथा सम्पन्नं राज्यमिच्छंस्तो व्यक्तं प्राप्य अभिषेचनम् आवां हन्तुं समभ्येति कैकेय्या भरतस्सुतः एष वै सुमहान् श्रीमान् विटपी सम्प्रकाशते विराजति उज्ज्वलस्कन्दः कोविदारध्वजः रथे भजन्ति एते यथा कामम् अश्वान् आरुह्य शीघ्रगान् एते भ्राजन्ति संहृष्टाः गजान् आरुह्य सादिनः गृहीत धनुषौ आवां गिरिं वीर आश्रयावहे अथवा इह एव तिष्ठावः सन्नद्धौ उद्यत आयुधौ अपि नौ वशम् आगच्छेत् कोविदारध्वजः रणे अपि द्रक्ष्यामि भरतं यत्कृते व्यसनं महत् त्वया राघव सम्प्राप्तं सीदया च मया तथा यन्निमित्तं भवान् राज्याच्युतः राघव शाश्वतात् सम्प्राप्तो अयम् अरिहि वीर भरतः वद्य एव हि भरतस्य वदे दोषं न अहं पश्यामि राघव पूर्व अपकारिणं हत्वा न हि अधर्मेण युज्यते पूर्व अपकारी भरतः त्यागे अधर्मश्च राघव एतस्मिन् निगते कृष्णाम् अनुषादि वसुन्धराम् अद्य पुत्रं हृतं संख्ये कैकेयी राज्यकामुका मया पश्ये सुदुःखार्ता हस्ति भिन्नमिव द्रुमम् कैकेयीं च वदिष्यामि स अनुबन्धां स बान्धवां कलुषेण अद्य महता मेदिनी परिमुच्यताम् अद्य इमं संयतं क्रोधम् असत्कारं च मानद मोक्ष्यामि शत्रुसैन्येषु कक्षेषु इव हुताशनम् अद्य एव चित्रकूटस्य काननं निशितैः शरैः चिन्दन् शत्रुशरीराणि करिष्ये शोणित उच्चितं शरैः निभिन्न हृदयान् कुञ्जरान् तुरंगान् तथा श्वापदा परिकर्षन्तो नरांश निगतान् मया शराणां धनुषश्च अहम् अनृणः अस्मिन् महावने ससैन्यं भरतं हत्वा भविष्यामि न संशयः। इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 96तमः सर्गः। सीतारामाभ्यां नमः। 97तमः सर्गः।
सुसंरब्धं तो सौमित्रं लक्ष्मणं क्रोधमूर्छितं रामस्तु परिसान्त्व्य अथ वचनं च इदमब्रवीत् किमत्र धनुषा कार्यम् असिना वासचर्मणा महाबले महोत्साहे भरते स्वयमागते पितुः सत्यं प्रतिश्रुत्य हत्वा भरतमाहवे किं करिष्यामि राज्येन स अपवादेन लक्ष्मण यद्द्रव्यं बान्धवानां वा मित्राणां वा क्षये भवेत् न अहं तत्प्रतिगृह्णीयां भक्ष्यान् विषकृतानिव धर्मम् अर्थं च कामं च पृथिवीं चापि लक्ष्मण इच्छामि भवताम् अर्थे एतत् प्रतिशृणोमि ते भ्रातॄणां संग्रहार्थं च सुखार्थं चापि लक्ष्मण राज्यम् अपि अहम् इच्छामि सत्त्वेन आलभे न इयं मम मही सौम्य दुर्लभा सागर अम्बरा न हि इच्छेयम् अधर्मेण शक्रत्वम् अपि लक्ष्मण यद्विना भरतं त्वां च शत्रुघ्नं वापि मानद भवेत् मम सुखं किञ्चित् भस्म तत्कुरुतां शिखी मन्ये अहम् आगतः अयोध्यां भरतः भ्रातृवत्सलः मम प्राणैः प्रियतरः कुलधर्मम् अनुस्मरन् श्रुत्वा प्रव्राजितं मां हि जटावल्कलधारिणं जानक्या सहितं वीर त्वया च पुरुषोत्तम स्नेहेन आक्रान्तहृदयः शोकेन आकुलित इन्द्रियः द्रष्टुम् अभ्यागतः हि एष भरतः न अन्यथागतः अम्बां च कैकेयीं ऋष्य भरतश्च अप्रियं वदन् प्रसाद्य पितरं श्रीमान् राज्यं मे दातुमागतः प्राप्तकालं यथा एषः अस्मान् भरतः द्रष्टुमर्हति अस्मासु मनसापि एष न अहितं किञ्चित् आचरेत् विप्रियं कृतपूर्वं ते भरतेन कदानु किम् ईदृशं वा भयं ते अद्य भरतं यद्विशङ्कसे न हि ते निष्ठुरं वाच्यः भरतः न अप्रियं वचः अहं हि अप्रियम् उक्तः स्यां भरतस्य अप्रिये कृते कथं नो पुत्राः पितरं हन्युः कस्यांश्चित् आपदि भ्राता वा भ्रातरं हन्यात् सौमित्रे प्राणमात्मनः यदि राज्यस्य हेतोः त्वामिमां वाचं प्रभाषसे वक्ष्यामि भरतं दृष्ट्वा राज्यम् अस्मै प्रदीयताम् उच्यमानः हि भरतः मया लक्ष्मण तद्वचः राज्यम् अस्मै प्रयच्छ इति बाणमित्येव सम्मन्स्यते तथा उक्तः धर्मशीलेन भ्रात्रा तस्य हिते रतः लक्ष्मणः प्रविवेश स्वानि गात्राणि लज्जया तद्वाक्यं लक्ष्मणः श्रुत्वा व्रीडितः प्रत्युवाचः त्वां मन्ये द्रष्टुमायातः पिता दशरथः स्वयं व्रीडितं लक्ष्मणं दृष्ट्वा राघवः प्रत्युवाचः एष मन्ये महाबाहुः इह अस्मान् द्रष्टुमागतः अथवा नौ ध्रुवं मन्ये मन्यमानः सुखौचितौ वनवासम् अनुध्याय गुहाय प्रतिनेष्यति इमां चापि एष वैदेहीं अत्यन्तसुखसेविनी पिता मे राघवः श्रीमान् वनाद् आदाय यास्यति एतौ तौ सम्प्रकाशेते गोत्रवन्तौ मनोरमौ वायुवेगसमौ वीरौ जवनौ तुरगौ उत्तमौ स एष सुमहाकायः कम्पते वाहिनी मुखे नागः शत्रुञ्जयः नाम वृद्धः तातस्य धीमतः न तु पश्यामि तत्श्रुता शत्रं पाण्डुरं लोकविश्रुतं पितुः दिव्यं महाभाग संशयः भवति इह मे वृक्ष अग्रात् अवरोह त्वं कुरु लक्ष्मण मद्वचः इतीव रामः धर्मात्मा सौमित्रं तमुवाचः अवतीर्य तु साल अग्रात् तस्मात् समितिञ्जयः लक्ष्मणः प्राञ्जलिर्भूत्वा तस्थौ रामस्य पार्श्वतः भरतेन अथ सन्दिष्टा सम्मर्दः न भवेतिति समन्तात् तस्य शैलस्य सेनावासमकल्पयत् अद्यर्धम् इक्ष्वाकु चमु योजनं पर्वतस्य पार्श्वे न्यविशत् आवृत्य वाजी नराकुला सा चित्रकूटे भरतेन सेना धर्मं पुरस्कृत्य निधूय दर्पं प्रसादनार्थं रघुनन्दनस्य विरोचते नीतिमता प्रणीता इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 97तमः सर्गः सीतारामाभ्यां नमः। 98तमः सर्गः निवेशसेनां तु विभुः पद्भ्यां पादवतां वरः अभिगन्तुं स काकुस्थं येष गुरुवर्तकं निविष्टमात्रे सैन्ये तु यथा
उद्देशं विनीतवत् भरतः भ्रातरं वाक्यं शत्रुघ्नम् इदमब्रवे क्षिप्रं वनमिदं सौम्य नरसङ्गैः समन्ततः लुब्धैश्च सहितैः येभिः त्वम् अन्वेषितुम् अर्हसि गुहः ज्ञातिसहस्रेण शरच्चापासिपाणिना सम् अन्वेषतु काकुस्तौ अस्मिन् परिवृतः स्वयम् अमात्यैः सह पौरैश्च गुरुभिश्च द्विजातिभिः सह सर्वं चरिष्यामि पद्यां परिवृतः स्वयं यावत् न रामं दृच्छामि लक्ष्मणं वा महाबलं वैदेहीं वा महाभागां न मे शान्तिः भविष्यति यावत् न चन्द्रशङ्काशं तद्रक्ष्यामि शुभ आननं भ्रातुः पद्मविशालाक्षं न मे शान्तिर्भविष्यति सिद्धार्थः खलु सौमित्रिः यश्चन्द्रविमल उपमं मुखं पश्यति रामस्य राजीव अक्षं महाद्युतिं यावत् न चरणौ भ्रातुः पार्थिव व्यञ्जन अन्वितौ शिरसा प्रगृहीष्यामि न मे शान्तिर्भविष्यति यावत् न राज्यार्हः पितृपैतामहे स्थितः अभिषिक्तः जलक्लिन्नः न मे शान्तिर्भविष्यति कृतकृत्या महाभागा वैदेही जनकात्मजा भर्तारं सागरान्त्यायाः पृथिव्यायान् या अनुगच्छति शुभश्चित्रकूटः असौ गिरिराजसमो गिरिः यस्मिन् वसति काकुस्तः कुबेर इव नन्दने कृतकार्यम् इदं दुर्गवनं व्यालनिषेवितं यद् अद्यास्ते महाराजः रामः शस्त्रभृताम्बरः एवमुक्त्वा महाबाहुः भरतः पुरुषऋषभः पद्भ्यामेव महातेजाः प्रविवेश महद्वनं स तानि द्रुमजालानि जातानि गिरिसानुषो पुष्पित अग्राणि मध्येन जगाम वदतां वरः स गिरिश्चित्रकूटस्य सालमारुह्य सत्वरं रामाश्रमगतस्य अग्नेः ददर्श ध्वजम् उश्रितम् तं दृष्ट्वा भरतः श्रीमान् मुमोद सख बान्धवः अत्र राम इति ज्ञात्वा गतः पारमिव अम्बसः स चित्रकूटे तु गिरौ निशम्य रामाश्रमं पुण्यजनोपपन्नं गुहेन सार्धं त्वरितः जगाम पुनर्निवेश्यैव चमु महात्मा इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 98तमः सर्गः सीतारामाभ्यां नमः 99तमः सर्गः निविष्टायां तु सेनायाम् उत्सुकः भरतस्ततः जगाम भ्रातरं द्रष्टुं शत्रुघ्नम् अनुदर्शयन् ऋषिं वसिष्ठं सन्दिश्य मातृः मे शीघ्रमानय इति त्वरितम् अग्रे स जगाम गुरुवत्सलः सुमन्त्रः तु अपि शत्रुघ्नम् अदूरात् अन्वपद्यत रामदर्शनजः तर्षः भरतस्य इव तस्य च गच्छेत् न गच्छन्नेव अथ भरतः तापस आलय संस्थिता भ्रातुः पर्णकुटीं श्रीमान् उटजं च ददर्शः शालायास्तु अग्रतः तस्याः ददर्श भरतः तदा काष्ठानि च अवभग्नानि पुष्पाणि उपचितानि च स लक्ष्मणस्य रामस्य ददर्श श्री आश्रमम् ईयुषः कृतं वृक्षेषु अभिज्ञानं कुशचीरैः क्वचित् ददर्श च वने तस्मिन् मखतः सञ्चयान् कृतान् मृगाणां महिषाणां च करीशैः शीतकारणात् गच्छन्नेव महाबाहुः द्युतिमान् भरतः तदा शत्रुघ्नं च अब्रवीत् हृष्टः तान् अमात्यांश्च सर्वशः मन्ये प्राप्ता स्म तं देशं भरद्वाजः यमब्रवीत् न अतिदूरे हि मन्ये अहं नदी मन्दाकिनीमितः उच्चैः बद्धानि चीराणि लक्ष्मणेन भवेत् अयम् अभिज्ञातकृतः पन्था विकाले गन्तुमिच्छता इतश्च उदात्तदन्तानां कुञ्जराणां तरस्विनां शैलपार्श्वे परिक्रान्तम् अन्योन्यम् अभिगर्जताम् यमेव आदातुमिच्छन्ति तापसाः सततं वने
तस्य असौ दृश्यते धूमः सङ्कुलः कृष्णवर्त्मनः। अत्राहं पुरुषव्याघ्रं सत्कारकारिणम् आर्यं द्रक्ष्यामि संहृष्टं महर्षिम् इव राघवम्। अथ गत्वा मुहूर्तं तु चित्रकूटं स राघवः मन्दाकिनीमनुप्राप्तः तं जनं च इदमब्रवीत्। जगत्यां पुरुषव्याघ्र आस्ते वीरासने रतः जनेन्द्रः निर्जनं प्राप्य दिङ्मे जन्म स जीवितम्। मत्कृते व्यसनं प्राप्तः लोकनाथः महाद्युतिः सर्वान् कामान् परित्यज्य वने वसति राघवः इति लोकसमाकृष्टः पादेषु अद्य प्रसादयन् रामं तस्य पतिष्यामि सीतया लक्ष्मणस्य च। एवं च विलपन्स्तस्मिन् वने दशरथात्मजः ददर्श महतीं पुण्यां पर्णशालां मनोरमां सालताल अश्वकर्णानां पर्णैः बहुभिः आवृता विशालां मृदुविस्तीर्णां कुशैः वेदीम् इव अध्वरे शक्रायुधनिकाशैश्च कार्मुकैः भारसाधनैः रुक्मपृष्ठैः महासारैः शोभितां शत्रुबाधकैः अर्करश्मिप्रतीकाशैः घोरैस्तूर्णगतैः शरैः शोभितां दीप्तवदनैः सर्पैर्भोगवतीम् इव महारजतवासोभ्याम् असिभ्यां च विराजिता रुक्मबिन्दुविचित्राभ्यां चर्मभ्यां चापि शोभितां गोदाङ्गुलित्रैः आसक्तैः चित्रकाञ्चनभूषितैः हरिसङ्गैः अनादृश्यां मृगैः सिंहगुहाम् इव प्राक् प्रवणां वेदीं विशालां दीप्तभावकां ददर्श भरतः तत्र पुण्यां रामनिवेशने निरीच्य स मुहूर्तं तो ददर्श भरतो गुरुम् उटजे राममासीनं जटामण्डलधारिणं कृष्णाजिनधरं तं तो चीरवल्कलवाससं ददर्श राममासीनम् अभितः पावकोपमं सिंहस्कन्दं महाबाहुं पुण्डरीकनिवेक्षणम् पृथिव्याः सागरान्तायाः भर्तारं धर्मचारिणम् उपविष्टं महाबाहुं ब्रह्माणम् इव शाश्वतं तण्डिले दर्भसंस्तीर्णे सीतया लक्ष्मणेन च तं दृष्ट्वा भरतः श्रीमान् शोकमोहपरिप्लुतः अभ्यधावत धर्मात्मा भरतकेकयीसुतः दृष्ट्वा एव विललाप आर्तः बाष्पसन्दिग्धया गिरा अशक्नुवन् वारयितुं धैर्यात् वचनम् अब्रुवन् यः संसदि प्रकृतिभिः भवेत् युक्त उपासितुं वन्यैः मृगैः उपासीनः सो अयमास्ते मम अग्रजः वासोभिः बहुसाहस्रैः यो महात्मा पुरा उचितः मृग अजिने सो अयम् इह प्रवस्ते धर्ममाचरन् अधारयत् यः विविधान् चित्राः सुमनसः सदा सो अयं जटाभारम् इमं सहते राघवः कथं यस्य यज्ञैः यथादिष्टैः युक्तः धर्मस्य सञ्चयः शरीरक्लेशसम्भूतं स धर्मं परिमार्गते चन्दनेन महार्घेण यस्य अङ्गम् उपसेवितं मलेन तस्य अङ्गम् इदं कथम् आर्यस्य सेव्यते मन्निमित्तम् इदं दुःखं प्राप्तः रामः सुकोचितः दिग्जीवितं निशंसस्य मम लोकविगर्हितम् इत्येवं विलपन् दीनः प्रस्विन्नमुखपङ्कजः पादौ अप्राप्य रामस्य पपात भरतः रुदन् दुःखाभितप्तः भरतः राजपुत्रः महाबलः उक्त्वा आर्य इति सकृद् दीनं पुनर्न उवाच किञ्चन बाष्पैः पिहितकण्ठश्च प्रेक्ष्य रामं यशस्विनम् आर्य इत्येव अभिसंकृष्य व्याहर्तुं न शकत् ततः शत्रुघ्नश्चापि रामस्य ववन्दे चरणौ रुदन् तौ उभौ च समालिङ्ग्य रामः अपि अश्रूणि अवर्तयत् ततः सुमन्त्रेण गुहेन चैव समीयतु राजसुतौ अरण्ये दिवाकरश्चैव निशाकरश्च यथा अम्बरे शुक्रबृहस्पतिभ्यां तान् पार्थिवान् वारणयूतपार्हान् समागतांस्तत्र महति अरण्ये वनौकसः ते अभिसमीच्य सर्वे तु अश्रूणि अमुञ्चन् प्रविहाय हर्षम्। इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 99तमः सर्गः। सीतारामाभ्यां नमः। 100तमः सर्गः। जटिलं क्षीरवसनं प्राञ्जलिं पतितं भुवि ददर्श रामः दुर्दर्शं युगान्ते भास्करं यथा कथञ्चित् अभिज्ञाय
विवर्णवदनं कृशं भ्रातरं भरतं रामः परिजग्राहपाणिना आग्राय रामः तं मूर्ध्नि परिष्वज्य च राघवम् अङ्के भरतमारोप्य पर्यपृच्छत सादरं क्व नो ते अभूत् पिता तात यद् अरण्यं त्वम् आगतः न हि त्वं जीवितः तस्य वनमागन्तुम् अर्हसि चिरस्य बत पश्यामि दूरात् भरतमागतं दुष्प्रतीकम् अरण्ये अस्मिन् किं तात वनमागत कच्चित् नो दरते तात राजा यत्त्वम् इह आगतः कच्चित् न दीनः सहसा राजा लोकान्तरं गतः कच्चित् सौम्येन ते राज्यं भ्रष्टं बालस्य शाश्वतं कच्चित् शुश्रूषसे तात पितुः सत्यपराक्रमं कच्चित् दशरथः राजा कुशली सत्यसङ्गरः राजसूय मेधानाम् आहर्ता धर्मनिश्चितः कच्चित् ब्राह्मणः विद्वान् धर्मनित्यः महाद्युतिः इक्ष्वाकूणाम् उपाध्यायः यथावत् तात पूज्यते तात कच्चित् च कौसल्या सुमित्रा च प्रजावती सुखिनी कच्चित् आर्या च देवी नन्दति कैकेयी कच्चित् विनयसम्पन्नः कुलपुत्रः बहुश्रुतः अनसूयुः अनुद्रष्टा सत्कृतः ते पुरोहितः कच्चित् अग्निषु ते युक्तः विधिज्ञः मतिमान् ऋजुः हुतं च होष्यमाणं च काले वेदयते सदा कच्चित् देवान् पितॄन् भृत्यान् गुरून् पितृसमानभि वृद्धांश्च तात वैद्यांश्च ब्राह्मणांश्च अभिमन्यसे इषु अस्त्रवरसम्पन्नम् अर्थशास्त्रविशारदं सुधन्वानम् उपाध्यायं कच्चित् त्वं तात मन्यसे कच्चित् आत्मसमाः शूराः श्रुतवन्तः जितेन्द्रियाः कुलीनाश्च इङ्गितज्ञाश्च कृताः ते तात मन्त्रिणः मन्त्रः विजयमूलं हि राज्ञां भवति राघव सुसंवृतः मन्त्रिदुरैः अमात्यैः शास्त्रकोविदैः कच्चित् निद्रावशं न येषि कच्चित् काले अवबुध्यसे कच्चित् च अपररात्रेषु चिन्तयसि अर्थनैपुणं कच्चित् मन्त्रयसे न एकः कच्चित् न बहुभिः सह कच्चित् ते मन्त्रितः मन्त्रः राष्ट्रं न परिधावति कच्चिदर्थं विनिश्चित्य लघुमूलं महोदयं क्षिप्रमारभसे कर्म न दीर्घयसि राघव कच्चित् नो सुकृतानि एव कृतरूपाणि वा पुनः विदुः ते सर्वकार्याणि न कर्तव्यानि पार्थिवाः कच्चित् न तर्कैः युक्त्या वा ये चापि अपरिकीर्तिताः त्वया वा तव वा अमात्यैः बुध्यते तात मन्त्रितं कच्चित् च सहस्रैर्मूर्खाणाम् एकमिच्छसि पण्डितं पण्डितः हि अर्थकृत्स्रेषु कुर्यात् निःश्रेयसं महत् सहस्राणि अपि मूर्खाणां यदि उपास्ते महीपतिः अथवापि अयुतानि एव नास्ति तेषु सहायता एक अपि अमात्यः मेधावी शूरः दक्षो विचक्षणः राजानं राजपुत्रं वा प्रापयेत् महतीं श्रियं कच्चित् मुख्या महत्सु एव मध्यमेषु च मध्यमाः जगन्याश्च जगन्येषु भृत्यास्ते तात योजिताः अमात्यान् उपदातीतान् पितृपैतामहान् शुचीन् श्रेष्ठान् श्रेष्ठेषु कच्चित् त्वं नियोजयति कर्मसु कच्चित् अग्रेण दण्डेन वृषम् उद्वेजिताः प्रजाः राष्ट्रे तव अवजानन्ति मन्त्रिणः कैकेयीसुत कच्चित् त्वां न अवजानन्ति याजकाः पतितं तथा यथा उग्रपतिगृहीतारं कामयानम् इव स्त्रियः उपायकुशलं वैद्यं भृत्यसन्दूषणे रथं शरम् ऐश्वर्यकामं शूरम् ऐश्वर्यकामं च यः हन्ति न स हन्यते कच्चित् दृष्टश्च शूरश्च धृतिमान् मतिमान् शुचिः कुलीनश्च अनुरक्तश्च दक्षः सेनापतिः कृतः बलवन्तश्च कच्चित्ते मुख्या युद्धविशारदाः दृष्ट अपदानाः
विक्रान्ताः त्वया सत्कृत्यमानिताः कच्चित् बलस्य भक्तं च वेतनं च यथा उचितं सम्प्राप्तकालं दातव्यं ददासि न विलम्बसे काल अतिक्रमेण हि एव वेतनयोः भृताः भर्तुः अपि अतिकुप्यन्ति सो अनर्थः सुमहान् कृतः कच्चित् सर्वे अनुरक्ताः त्वां कुलपुत्राः प्रधानतः कच्चित् प्राणां तव अर्थेषु सन्त्यजन्ति समाहिताः कच्चित् जानपदो विद्वान् दक्षिणः प्रतिभानवान् यथोक्तवादी दूतः ते कृतः भरतपण्डितः कच्चित् अष्टादशान्येषु स्वपक्षे 10 5 च त्रिभिः अभिज्ञातैः वत्सि तीर्थानि चारकैः कच्चित् व्यपास्तान् अहितान् प्रतियातांश्च सर्वदा दुर्बलान् अवज्ञाय वर्तसे रिपुसूदन कच्चित् न लोकायतिकान् ब्राह्मणान् तात सेवसे अनर्थकुशला हि एते बाला पण्डितमानिनः धर्मशास्त्रेषु मुख्येषु विद्यमानेषु दुर्बुधाः बुद्धिम् आन्वीचिकीं प्राप्य निरर्थं प्रवदन्ति ते वीरैः अद्युषितां पूर्वम् अस्माकं तातपूर्वकैः सत्यनामां दृढद्वारां हस्ति अश्वरथसङ्कुलां ब्राह्मणैः क्षत्रियैर्वैश्यैः स्वकर्मनिरतैः सदा जितेन्द्रियैः महोत्साहैः वृताम् आर्यैः सहस्रशः प्रसादैः विविध आकारैः वृतां वैद्यजनाकुलां कच्चित् समुदितां स्फीताम् अयोध्यां परिरक्षसे कच्चित् चैत्यशतैः जुष्टः सुनिविष्टजनाकुलः देवस्थानैः प्रभाभिश्च तटाकैश्च उपशोभितः प्रहृष्टनरनारीकः समाज उत्सवशोभितः सुकृष्टसीमापशुमान् हिंसाभिः अभिवर्जितः अदेव मातृकः रम्यः श्वापदैः परिवर्जितः परित्यक्तः भयैः सर्वैः कनिभिः च उपशोभितः विवर्जितः नरैः पापैः मम पूर्वैः सुरक्षितः कच्चित् जनपदः स्वीतः सुखं वसति राघव कच्चित् ते दयिताः सर्वे कृषिगोरक्षजीविनः वार्तायां संश्रितः तात लोको अयं सुखमेधते तेषां गुप्तिपरिहारैः कच्चित् ते भरणं कृतं रक्ष्या हि राज्ञा धर्मेण सर्वे विषयवासिनः कच्चित् स्त्रियः सान्त्वयसे कच्चित् ताः ते सुरक्षिताः कच्चित् न श्रद्धास्य आसां कच्चित् गुह्यं न भाषसे कच्चित् नागवनं गुप्तं कच्चित् ते सन्ति धेनुकाः कच्चित् न गणिकाश्वानां कुञ्जराणां च तृप्यसि कच्चित् दर्शयसे नित्यं मानुषाणां विभूषितम् उत्थाय पूर्वाह्णे राजपुत्र महापते कच्चित् न सर्वे कर्मान्ताः प्रत्यक्षाः ते अविशङ्कया सर्वे वा पुनरुत्सृष्टाः मध्यमेव अत्र कारणं कच्चित् दुर्गाणि सर्वाणि धनधान्य आयुध उदकैः यन्त्रैश्च प्रतिपूर्णानि तथा शिल्पी धनुर्धरैः आयस्ते विपुलः कच्चित् अल्पतरो व्ययः अपात्रेषु न ते कच्चित् कोशः गच्छति राघव देवतार्थे च पितृर्थे ब्राह्मणाभ्य आगतेषु च योधेषु मित्रवर्गेषु कच्चित् गच्छति ते व्ययः कच्चित् आर्यो अपि शुद्धात्मा क्षारितश्चापकर्मणः अदृष्टः शास्त्रकुशलैः न लोभात् बध्यते शुचिः
गृहीतश्चैव पृष्टश्च काले दृष्टः सकारणः कच्चित् न मुच्यते चोरः धनलोभात् नरर्षभ व्यसने कच्चित् आड्यस्य दुर्बलस्य च राघव अर्थं विरागाः पश्यन्ति तव अमात्याः बहुश्रुताः यानि मिथ्याभिशस्तानां पतन्ति अश्रूणि राघव तानि पुत्रपशून् गृह्णन्ति प्रीत्यर्थम् अनुशासतः कच्चित् वृद्धांश बालांश वैद्यान् मुख्यांश राघव दानेन मनसा वाचा त्रिभिः एतैर्हि बुभूषसे कच्चित् गुरुंश्च वृद्धांश तापसान् देवतातिथीन् चैत्यांश सर्वान् सिद्धार्थान् ब्राह्मणांश्च नमस्यसि कच्चिदर्थेन वा धर्मेण वा पुनः उभौ वा प्रीतिलोभेन कामेन न विबाधसे कच्चित् अर्थं च कामं च धर्मं च जयताम्बर विभज्य काले कालज्ञः सर्वान् वरदसेवसे कच्चित् ते ब्राह्मणाः शर्म सर्वशास्त्रार्थकोविदाः आशंसन्ते महाप्राज्ञ पौरजानपदैः सह नास्तिक्यम् अनृतं क्रोधं प्रमादं दीर्घसूत्रताम् अदर्शनं ज्ञानवताम् आलस्यं पञ्चवृत्तिताम् एकचिन्तनम् अर्थानाम् अनर्थज्ञैः च मन्त्रणं निश्चितानाम् अनारम्भं मन्त्रस्य अपरिरक्षणं मङ्गलादि अप्रयोगं च प्रत्युत्थानं च सर्वतः कच्चित् त्वं वर्जयसि एतान् राजदोषांश्च चतुर्दश दश पञ्च चतुर्वर्गान् सप्तवर्गं च तत्त्वतः अष्टवर्गं त्रिवर्गं च विद्यास्तिस्रश्च राघव इन्द्रियाणां जयं बुद्ध्वा षड्गुण्यं दैवमानुषं कृत्यं विंशतिवर्गं च तथा प्रकृतिमण्डलं यात्रादण्डविधानं च द्वियोनि सन्धिविग्रहौ कच्चिद् एतान् महाप्राज्ञः यथावत् अनुमन्यसे मन्त्रिभिः त्वं यथा उद्दिष्टं चतुर्भिः स्त्रिभिः एव वा कच्चित् समस्तैर्व्यवस्थैश्च मन्त्रं मन्त्रयसे बुध कच्चित्ते सफला वेदाः कच्चित्ते सफलाः क्रियाः कच्चित्ते सफलाधाराः कच्चित्ते सफलं श्रुतं कच्चित् एष एव ते बुद्धिः यथा उक्ता मम राघव आयुष्या च यशस्याः च धर्मकामार्थसंहिता यां वृत्तिं वर्तते तात यां च नः प्रतिप्रपितामहः तां वृत्तिं वर्तसे कच्चित् या च सत्पदगा शुभा कच्चित् स्वादुकृतं भोज्यं एको न अश्नासि राघव कच्चित् आशंसमानेभ्यः मित्रेभ्यः सम्प्रयच्छसि राजा तु धर्मेण हि पालयित्वा महीपति दण्डधरः प्रजानाम् अवाप्य कृष्णा वसुधां यथावत् इतश्च्युतः स्वर्गमुपैति विद्वान् इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 100तमः सर्गः। सीतारामाभ्यां नमः।